इदानीं शाब्दबोध प्रक्रिया विषये किञ्चित् वदामः। शाब्दबोधः नाम कः, स च कथं जायते, तस्मिन् शाब्दबोधे मतभेदेन मुख्यविशेष्यतया किं भासते इत्यादिकं वयम् अद्य पश्यामः। शब्दात् आगतः बोधः शाब्दबोधः। शाब्दः इति शब्दः योगरूढः, तत आगतः इत्यर्थे अण् प्रत्ययः भवति, तद्धितप्रत्ययः। शब्दात् आगतः अन्योपि कश्चन भवितुमर्हति, अतः शाब्दः इति शब्दः योगरूढः बुद्धिविशेषे पंकजादिशब्दवत्। वाक्यात् जायमानः बोधः शाब्दबोधः, अयञ्च वाक्यार्थबोधः इति व्यपदिश्यते। पदात् शाब्दबोधः अन्विताभिधानं भवति इति वदताम् प्राभाकराणां मतेपि केवलस्य एकस्य पदस्य अन्विताभिधायकत्वं न स्वीक्रियते। पदान्तर समभिव्याहारः तत्र अपेक्षितः। कदाचित् पदान्तरं नास्ति चेदपि अर्थ अध्याहार रूपा अर्थस्मृतिः अपेक्षिता भवति इति व्यवस्था वर्तते। पदानां तस्मिन् तस्मिन् अर्थे शक्तिग्रहः भवति, लक्षणाग्रहो वा भवति, गौणीवृत्तिग्रहो वा भवति। आलंकारिकाः व्यञ्जनावृत्तिम् अपि स्वीकुर्वन्ति, व्यञ्जनावृत्तिग्रहो वा कदाचित् भवति। एवं एतासां वृत्तीनां मध्ये कस्याश्चित् वृत्तेः अनुसन्धानं यदि भवति पदज्ञानेन, तदा तस्य तस्य पदार्थस्य उपस्थितिर्भवति। शक्यार्थस्य वा लक्ष्यार्थस्य वा गौणस्य अर्थस्य वा व्यङ्ग्यार्थस्य वा उपस्थितिर्भवति। तत्र केचन आचार्याः आलंकारिकाश्च तात्पर्याख्यां वृत्तिमपि स्वीकुर्वन्ति। प्रायः तात्पर्याख्या वृत्तिः न स्वीक्रियते। एवं पदात् पदार्थस्य उपस्थितिः भवति। तर्कताण्डवकाराः व्यासतीर्थाचार्यास्तु पदात् पदार्थस्य उपस्थितिं न स्वीकुर्वन्ति। शक्तिग्रहणे पदार्थः भासते, तेनैव शाब्दबोधे पदार्थः भासते, विषयो भवति इति तेषाम् आशयः। एवञ्च पदार्थाः उपस्थिताः भवन्ति चेत् अनन्तरं पदार्थानां परस्पर संसर्ग विषयकः बोधः शाब्दबोध नाम भवति। तत्र सर्वेपि दार्शनिकाः आकांक्षा योग्यता सन्निधिः इति शाब्दबोधे हेतुत्रयं स्वीकुर्वन्ति। आकांक्षा नाम
यत्पदेन विना यस्य अननुभावकता भवेत् आकांक्षा इति उक्तरीत्या यत्पद व्यतिरेक प्रयुक्त अन्वय अननुभावकत्वं पदान्तरस्य तयोः पदयोः आकांक्षा घटम् आनय इत्युक्तौ घटनिष्ठ कर्मता निरूपक आनयनं बोध्यते द्वितीयायाः कर्मत्वम् अर्थः तत्स्थाने घटः कर्मत्वम् आनयनम् इति प्रयोगे सत्यपि घटनिष्ठ कर्मताक आनयनं न बोध्यते अनेन किं ज्ञायते इति चेत् घटपदस्य अम्पदस्य च आकांक्षा वर्तते घटपदस्य कर्मत्वपदस्य च परस्परम् आकांक्षा नास्ति इति प्रकृतम् अनुसरामः घटम् आनय इत्यत्र आकांक्षा वर्तते आकांक्षायाः किं लक्षणम् इति चेत् इदानीम् उक्तम् यत्पदेन विना यस्य पदान्तरस्य अन्वय अनुभावकत्वं नास्ति तयोः पदयोः आकांक्षा इति परन्तु प्राचीनाः नैयायिकाः जिज्ञासां प्रति योग्यता आकांक्षा इति वदन्ति उदयनाचार्याः न्यायकुसुमाञ्जलौ तृतीयस्तबके स्मारित तदाक्षिप्तयोः अविनाभावे सति श्रोतरि तदुत्पाद्य संसर्ग अवगम प्रागभावः जिज्ञासां प्रति योग्यता इति अवदन् नवीन नैयायिकाः सामूहिव्याहारः योग्यता इति वदन्ति गंगेशोपाध्यायाः आचार्याः सामूहिव्याहार रूप आकांक्षां न स्वीकुर्वन्ति अयमेति पुत्रः राज्ञः पुरुषोपसार्यताम् इत्यत्र राज्ञः पुत्रः येति पुरुषः अपसार्यताम् इति अर्थवर्णनं कर्तुं शक्यते अयमेति पुत्रः राज्ञः पुरुषः अपसार्यताम् इत्यपि अर्थवर्णनं कर्तुं शक्यते उभयत्रापि पदयोः सामूहिव्याहार रूप आकांक्षा वर्तते अतः तात्पर्यं ज्ञातव्यम् इति चेत् तेनैव सामूहिव्याहार रूप आकांक्षायाः वैयर्थ्यं भवति इति गंगेशोपाध्यायाः लिखन्ति स्म नागेशभट्टाः वाक्यार्थबोध समय सामग्री आकांक्षा इति वदन्ति अस्मिन्नेव अर्थे योग्य पदार्थानां अन्वय अनुभवः ययोः पदयोः सामूहिव्याहारेण भवति तयोः पदयोः आकांक्षा इति तेषामाशयः वाक्यार्थ अपर्यवसानं योग्यता इति तर्कताण्डवकाराः वदन्ति एवमेव वेदांत परिभाषायाम् अपि तात्पर्य घटित आकांक्षा उक्ता वर्तते एवं तत्तन्मतानुसारेण आकांक्षा निरुक्ता वर्तते प्रसिद्धोऽयं वादः येन पदेन विना यस्य पदान्तरस्य अन्वय अननुभावकत्वं तयोः पदयोः आकांक्षा इति एवमेव योग्यता ज्ञानमपि कारणं योग्यता नाम अर्थ अबाधः बाधाभावः इति सामान्यतः उच्यते केचन
अयोग्यता ज्ञानं प्रतिबंधकं तदभावः कारणम् अतः योग्यता ज्ञानं न कारणम् इति वदन्ति। पदार्थे तत्र तद्वत्ता योग्यता परिकीर्तिता इति कारिकावळि। शाब्दबोधस्य अपि एकपदार्थे अपरपदार्थ संसर्ग अवगाहित्वं योग्यता ज्ञानस्यापि तादृशत्वमेव, परन्तु संशय निश्चय साधारण योग्यता ज्ञानत्वेन योग्यता ज्ञानस्य कारणत्वं शाब्दबोधस्तु निश्चयात्मक एव भवति इति अनयोर्भेदः इति नवीन नैयायिकाः वदन्ति। दिनकरीये अयोग्यता निश्चयाभावः प्रतिबंधकः अभावविधया कारणमिति पक्षः खण्डितः। भाट्ट दीपिकायाः व्याख्याने भाट्टचिन्तामणौ अरुणाधिकरणे योग्यता ज्ञानं न कारणम् अयोग्यता निश्चयाभावः कारणम् इति विस्तरेण समाहितं वर्तते। योग्यता ज्ञानस्य कारणत्वं वा अयोग्यता निश्चयाभावस्य कारणत्वं वा स्वीकर्तव्यम्, अन्यथा वह्निना सिञ्चति इत्यत्र शाब्दबोधः वारयितुं न शक्यते। नागेशभट्टाः, तर्कताण्डवकाराः, व्यासतीर्थ, श्रीचरणाश्च अयोग्यार्थविषयक शाब्दबोधमपि स्वीकुर्वन्ति। एष वन्ध्यासुतो याति इत्यादौ शाब्दबोधः भवत्येव इति तेषाम् आशयः। अन्यथा वादिनोः कथा समये अपरस्य वादिनः यः शब्दप्रयोगः तत्र अयोग्यार्थकत्व निश्चयेपि परवादिनः कथं शाब्दबोधः भवति, न च तत्र शाब्दबोध एव न भवति इति न मन्तव्यम्। शाब्दबोधाभावे तस्य प्रत्युत्तरम् अनेन कथं दीयते। अतः एष वन्ध्यासुतो याति इत्यादौ शाब्दबोधः भवत्येव इति वदन्ति। गङ्गेशोपाध्यायस्तु तादृशस्थले शाब्दबोधः न स्वीक्रियते। पदानि च पदार्थम् उपस्थापयन्ति। उपस्थापित पदार्थानां परस्परं संसर्गः मानसज्ञाने भासते। इदञ्च मानसज्ञानम् आरोपरूपम् आहार्यरूपम् इति वदन्ति। एवं आसक्तिज्ञानमपि कारणम्। अव्यवधानेन पदार्थ उपस्थितिः अपेक्षिता। अव्यवधानेन पदानाम् उच्चारणम् अपेक्षितम्। प्रहरे प्रहरे असहोच्चरितानि पदानि न प्रमाणम् आसक्त्यभावात् इति तर्कसंग्रहे उक्तमस्ति। नवीन नैयायिकास्तु प्रहरे प्रहरे उच्चारणे सत्यपि शाब्दबोधः भवति यदि पदार्थानाम् उपस्थितिः
अव्यवधानेन भवति। अतः आसक्तिर्नाम अव्यवधानेन पदजन्य पदार्थोपस्थितिः इति ते वदन्ति। एवञ्च आकांक्षा योग्यता आसक्ति ज्ञानानि कारणभूतानि इति ज्ञायते। तात्पर्य ज्ञानमपि कारणं। तद्विषये वयं श्वः विचारयामः। भाट्टमतेपि आकांक्षादीनाम् आवश्यकता स्वीक्रियते। प्राभाकराः अपि वदन्ति अन्विताभिधानवादिनः ते आकांक्षा सन्निधि प्राप्त योग्य अर्थांतर संश्रितान् स्वार्थान् आहुः पदानीति व्युत्पत्तिः संश्रिता मया इति प्राभाकराणां श्लोकः। पदजातं श्रुतं सर्वं स्मारित अनन्वितार्थकं न्याय संपादित व्यक्ति पश्चात् वाक्यार्थ बोधकम् इत्यपि श्लोकः। न्याय संपादित व्यक्ति इति उल्लिखन् आकांक्षा योग्यतादीनां परिशीलनं शाब्दबोधं प्रति अपेक्षितम् इति प्रतिपादयति। एवञ्च शाब्दबोधे आकांक्षादीनाम् आवश्यकता वर्तते। तत्र अर्थाध्याहारपक्षः शब्दाध्याहारपक्षः इति पक्षद्वयं वर्तते। भाट्टमीमांसकाः शब्दाध्याहारवादिनः, नैयायिकाः शब्दाध्याहारवादिनः, प्राभाकरास्तु अर्थाध्याहारवादिनः। द्वारम् इत्यत्र पिधानरूप अर्थस्य स्मरणेन शाब्दबोधः भवति इति प्राभाकराः। अन्ये तु पिधेहि इति पदजन्य पदार्थोपस्थितिः अपेक्षिता, तत्र शब्दस्य स्मरणम् अपेक्षितम् इति वदन्ति। परन्तु प्राभाकरमते सर्वेषाम् अर्थानां स्मरणेन शाब्दबोधः न भवति। वार्तिककार भट्टपादानां मते पदानि विनापि शाब्दबोधः इष्यते। पश्यतः श्वेतम् आरूपं ह्रेषा शब्दञ्च शृण्वतः खुर निक्षेप शब्दञ्च श्वेतोश्वो धावति दिधीः दृष्टा वाक्य विनिर्मुक्ता इति वार्तिकम्। श्वेतरूपं पश्यति, ह्रेषा शब्दः श्रूयते, खुर निक्षेप शब्दश्च श्रूयते, श्वेतः अश्वः धावति इति धीः भवति। इयं धीः अन्वयबोधः एव इति तेषाम् आशयः। तस्य शाब्दबोधत्वं कथम् इत्यादि विचारः तैः तत्र क्रियते मीमांसकैः। यतः शैत्यं प्रत्यक्षेण अवगतम्। ह्रेषा शब्देन अश्वस्य अनुमानं कृतम्। खुर
निक्षेप शब्देन धावनम् अनुमितम् एवञ्च शब्दप्रयोगं विनैव अन्वयबोधः भवति इति भाट्टाः इमां रीतिं नैयायिकाः नाङ्गीकुर्वन्ति। तथात्वे अतिरिक्तप्रमितिः काचन स्वीकर्तव्या स्यात् शाब्दबोधः इति। शब्दः तत्र नान्वयात् इति तेषाम् आशयः। प्रकृतम् अनुसरामः। एवञ्च शाब्दबोधः आकाङ्क्षादिभिः जायते इति स्वीक्रियते चेत् अस्मिन् शाब्दबोधे आकारः कः, अस्मिन् शाब्दबोधे मुख्यविशेष्यः कः इति विचारः प्रवर्तते। तत्र शाब्दबोधः किं मुख्यविशेष्यकः भवति इति वयं यदि चिन्तयामः तदानीमेव शाब्दबोध आकारः अस्माभिः उपपादयितुं शक्यते। नैयायिकाः असति बाधके प्रथमान्त पदोपस्थापितः अर्थः शाब्दबोधे मुख्य विशेष्यतया भासते इति वदन्ति। भाट्टाः भावनैव हि वाक्यार्थः इति वार्तिकम् अनुसरन्तः तद्भूतानां क्रियार्थेन समाम्नायः इति सूत्रम् आम्नायस्य क्रियार्थत्वादि इति च सूत्रं प्रमाणयन्तः भावनैव मुख्यविशेष्यभूता इति वदन्ति। तत्र प्राचीन भट्टाः शाब्दी भावना मुख्यविशेष्यत्वेन स्वीकुर्वन्ति। नवीन भट्टाः अर्थी भावना मुख्यविशेष्यत्वेन स्वीकुर्वन्ति। वैयाकरणाः धात्वर्थः व्यापारः मुख्यविशेष्यः इति स्वीकुर्वन्ति। क्रियाप्रधानम् आख्यातं भावप्रधानम् आख्यातम् इत्यादि वचनानि तत्र प्रमाणभूतानि। भावप्रधानम् आख्यातम् इति निरुक्तं भवति। क्रियाप्रधानम् आख्यातम् इति तु न्यायवार्तिके उक्तमस्ति। प्राभाकराः कार्यं वाक्यार्थः इति वदन्तः अपूर्वमेव मुख्यविशेष्यम् आशेरते। न्यायमञ्जरीकाराः प्रथमान्तार्थस्य मुख्यविशेष्यत्वं न स्वीकुर्वन्ति। अद्वैत वेदान्तिनः भाट्ट मतम् अनुसरन्तोपि तत्त्वमसि इत्यादौ प्रथमान्तार्थस्य मुख्यविशेष्यत्वं स्वीकुर्वन्ति। अथवा तत्त्वमसि इत्यत्र अखण्डाकार वृत्तिः शाब्दबोधः जायते इति तेषां मतम्। अन्यत्र तु प्रथमान्तार्थस्य मुख्यविशेष्यत्वं स्वीकुर्वन्ति। आलङ्कारिकाः प्रथमान्तार्थ मुख्यविशेष्यकत्वं स्वीकुर्वन्ति। विशिष्टाद्वैत वेदान्तिनस्तु
आख्यातार्थ कर्तृ मुख्य विशेषकत्वं स्वीकुर्वन्ति। एवं स्थिते शाब्दबोधस्य आकारं पश्यामः। नैयायिकानां मते चैत्रः ग्रामं गच्छति इत्यत्र एवं वाक्यार्थबोधः। चैत्र सु ग्राम अम गमुधातुः ति प्रत्ययः इति षट् पदानि सन्ति। शक्तं पदम् इति तेषाम् अभिप्रायः। तत्र नैयायिकमते चैत्रः ग्रामं गच्छति इत्यत्र षट् पदानि सन्ति। चैत्रपदस्य चैत्रः अर्थः प्रथमा विभक्तेः कोऽपि अर्थः नास्ति, एकवचनस्य एकत्वम् अर्थः। ग्रामशब्दस्य ग्रामः अर्थः, अम्पदस्य कर्मत्वम् अर्थः। गमुधातोः गमनम् अर्थः, तिप्रत्ययस्य कृतिः अर्थः। वर्तमाने लट् इति अनुशासनात् तिप्रत्ययेन वर्तमानकालोऽपि बोध्यते। अत्र एकत्वविशिष्टश्चैत्रः ग्रामनिष्ठकर्मता निरूपक गमनानुकूल वर्तमान कृत्याश्रयः इति बोधः नैयायिकमते सामान्यतः इष्टः। चैत्रः घटं जानाति इत्यत्र घटविषयक ज्ञानाश्रयः चैत्रः इति बोधः इष्टः। कथं भवति इति चेत् तत्र आख्यातस्य कृतिः नार्थः, ज्ञानानुकूला कृतिः न भवति, ज्ञानेन हि कृतिः भवति। अतः तत्र आश्रयत्वे आख्यातस्य लक्षणा। घटम् इति द्वितीयायाः कर्मत्वं तत्र विषयता रूपम्। घटनिष्ठ विषयता निरूपक ज्ञान निरूपित वर्तमान आश्रयत्वान् एकत्व विशिष्टश्चैत्रः इति बोधः तत्र स्वीक्रियते। चैत्रेण ग्रामः गम्यते इत्यत्र तु चैत्रेण इति तृतीयायाः कर्तृत्वमर्थः। चैत्रनिष्ठ कर्तृता निरूपक गमनम्। तत्र आत्मनेपदस्य गम्यते इत्यत्र वर्तमानस्य कर्मत्वम् अर्थः। चैत्रनिष्ठ कर्मता निरूपक चैत्रनिष्ठ कर्तृता निरूपक गमन निरूपित वर्तमान कर्मत्व आश्रयः ग्रामः एकत्व विशिष्टः इति बोधः स्वीक्रियते। उभयत्रापि प्रथमान्तार्थः एव मुख्य विशेष्यः इति तेषाम् अभिप्रायः। प्रथमान्तार्थः मुख्य विशेष्यः इति सति संभवे स्वीक्रियते। अयम् आशयः। यत्र प्रथमान्तपद प्रयोगः नास्ति तत्र प्रथमान्तार्थस्य मुख्य विशेष्यत्वं नास्ति, वक्तुं न शक्यते। यथा पचति इत्येव प्रयुज्यते। तत्र पाकानुकूला वर्तमान कृतिः
इत्येव बोधः स्वीक्रियते। अतएव सति संभवे इति नैयायिकैः उच्यते। उक्तञ्च गदाधर भट्टाचार्यैः व्युत्पत्तिवादे आख्यातार्थ मुख्य विशेषकस्यापि बोधस्य संभवात् इति द्वितीया प्रकरणे। एवमेव चतुर्थी प्रकरणेपि तैः उक्तम् येषोर्घः शिवाय नमः इत्यत्र न च सर्वत्र प्रथमान्तार्थस्य मुख्य विशेष्यता नियमः इति भणितं वर्तते। अतः नैयायिकानां प्रथमान्तार्थ मुख्य विशेष्यकत्वे आग्रहः नास्ति इति अयं कश्चन विषयः वर्तते। घटः नश्यति इत्यत्र आख्यातस्य प्रतियोगित्वे लक्षणः इति ते वदन्ति। सर्वत्र स्वीकर्तव्यं वर्तते इति निर्बन्ध कर्तुं न शक्यते इति अस्माभिः इदानीम् उक्तमस्ति। प्रथमान्तार्थः मुख्य विशेषतया स्वीकर्तव्यः सति संभवे इत्यत्र युक्तिः पंडितश्चैत्रः इति यत्र क्रियापद समुभिव्याहारः नास्ति तत्र प्रथमान्तार्थस्यैव मुख्य विशेष्यत्वं वक्तव्यं भवति। तत्र क्रियापदाभावात् क्रियायाः भावनायाः वा मुख्य विशेष्यत्वं वक्तुं न शक्यते इति। पचति कल्पं पचति भवति इत्यादि प्रयोगाः सन्ति। महाभाष्य उदाहृताः ते प्रयोगाः। पचति भवति इत्यत्र पाकानुकूल कृतेः अस्तित्वम् उच्यते। तत्र पाकानुकूल कृतिवृत्ति सत्ताश्रयत्वम् इति बोधः भाट्टमते स्वीक्रियते, नैयायिकमतेपि स्वीकर्तुं शक्यते। न केवलं तत्, देवदत्तः गच्छति तस्य पादयोः अभिवादय इति कश्चन प्रयुङ्क्ते। तस्य इत्यनेन पूर्ववाक्यार्थ बोधे यः मुख्य विशेष्यः स एव सामान्यतः परामृश्यते। यदि पूर्ववाक्यार्थ बोधे देवदत्तः प्रथमान्तार्थः मुख्य विशेष्यः न भवति तदा तस्य इत्यत्र तस्य परामर्शः न भवति। इदं पदवाक्य रत्नाकरे उक्तं, प्रयाति पुरुषस्तस्य पादयोः अभिवादय इत्यादौ प्रथमान्तार्थः प्राधान्यात् मृष्यते तदा, मृष्यते नाम परामृश्यते इत्यर्थः, तदा नाम तच्छब्देन इति। असति बाधके एवं भवति। दशैते राजमातंगाः तस्यैवामि तुरंगमाः इत्यत्र तच्छब्देन पूर्ववाक्यार्थ बोधे अप्रधानभूतः राजा परामृश्यते। कहोळपत्रं पित्तघ्नं नाडी तस्य कफापः इत्यत्रापि अपवादः वर्तते। एवञ्च नैयायिकमते प्रथमान्तार्थः मुख्य विशेष्यः भवितुम् अर्हति। न केवलं तत्, वैयाकरणाः अपि
कदाचित् क्रिया मुख्य विशेषकत्वं न स्वीकुर्वन्ति। उदाहरणं व्याकरणम् अधीते वेत्ति वा वैयाकरणः इति भवति। तत्र व्याकरणम् अधीते वेत्ति वा इत्यत्र व्याकरणकर्मकम् अध्ययनम् इति बोधः ईष्यते विग्रहवाक्यात् वृत्तितः। व्याकरणाध्ययनकर्ता इत्येव बोधः स्वीक्रियते। एवञ्च वैयाकरणमतेपि कुत्रचित् क्रियाप्रधानकत्वाभावः स्वीकृतः वर्तते इति वदन्ति। आहुश्च वैयाकरणधुरन्धराः आख्यातं तद्धितकृतोः यत्किञ्चिदुपदर्शकं गुणप्रधानभावस्य तत्र दृष्टो विपर्ययः इति। प्रथमान्तार्थः मुख्यविशेष्यः भवति इत्यत्र उदयनाचार्याणामपि वाक्यं वर्तते। अतएव यावदुक्तं भवति वर्तमानकालीन पाकानुकूल कृतिमान् तावदुक्तं भवति पचतीति इति न्यायकुसुमाञ्जलि ग्रन्थः। एवं नैयायिकमतं स्थितम्। भाट्टास्तु भावना मुख्यविशेषकत्वं वदन्ति। आम्नायस्य क्रियार्थत्वात् अनर्थक्यम् अतदर्थानां तस्माद् अनित्यम् उच्यते इति अर्थवादाधिकरणे पूर्वपक्षसूत्रम्। क्रियार्थत्वाद् इत्यस्य अंशत्रय विशिष्ट भावना प्रतिपादकत्वात् आम्नायस्य इत्यर्थः। यद्यपि इदं पूर्वपक्षसूत्रम् अयं विषयः सिद्धान्ते इष्टः, तद्भूतानां क्रियार्थेन समाम्नायः इति सूत्रं वर्तते, सिद्धान्तसूत्रं प्रथमपादे। तत्र वाक्याधिकरणे क्रियार्थेन समाम्नायः क्रियार्थत्वेन उच्चारणम् इत्युक्तम्। क्रिया नाम अंशत्रय विशिष्ट भावना। अंशत्रयं तु प्रसिद्धमेव। साध्यं साधनम् इति कर्तव्यता इति। अंशत्रय विशिष्ट भावना वाक्यार्थः इति तेषां मतम्। खण्डदेवाचार्यैः विस्तरेण एतत् प्रतिपादितं भावार्थाधिकरणे तथा भाट्टरहस्ये च। किमिति सुबर्थ लिंगसंख्या व्यतिरिक्त प्रातिपदिकार्थ भिन्नः सर्वोपि अर्थः भावनायामेव अन्वे। आचार्याः खण्डदेवाचार्याः सत्वप्रधानानि नामानि भावप्रधानम् आख्यातमिति निरुक्तद्वयं प्रमाणीकुर्वन्ति। लिंगसंख्यान्वय योग्यं सत्वं भवति। सुबर्थ लिंगसंख्ययोः प्रातिपदिकार्थे अन्वयः अथवा प्रातिपदिकार्थद्वारा सामानाधिकरण्य संबंधेन कर्तृत्व करणत्वादिरूप विभक्त्यर्थे अन्वयः।
समान अभिधान श्रुत्या इति वदति। लिंगसंख्ययोः भावनायाम् अन्वयः न, अतः सुबर्थ लिंगसंख्या व्यतिरिक्त इत्युक्तम्। प्रातिपदिकार्थः तयोस्तु प्रत्ययः प्राधान्येन इति अनुशासनं वर्तते। प्रकृत्यर्थं प्रति प्रत्ययार्थः प्रधानभूतः इति तस्य अनुशासनस्य अर्थः। तेन अनुशासनेन प्रकृत्यर्थः प्रत्ययार्थे कर्तृत्वादौ अन्वेति। कर्तृत्व करणत्वादिकम् अखण्डोपाधिः इति स्वीक्रियते तैः। धात्वर्थः भावनायाम् अन्वेति। भावना नाम अर्थी भावना। लिंग भवति चेत् लिंगर्थ शाब्दी भावना, सापि अर्थी भावनायाम् अन्वेति। एवञ्च चैत्रः ग्रामं गच्छति इत्यत्र चैत्रनिष्ठ कर्तृता निरूपिका, ग्रामनिष्ठ कर्मता निरूपक भावना, गमन विशिष्टा सा। पुनः उच्यते चैत्रनिष्ठ कर्तृता निरूपिका ग्रामनिष्ठ कर्मता विशिष्टा। कर्मता विशिष्टत्वञ्च स्वनिरूपक गमन अनुकूलत्व संबंधेन, तथा च ग्रामनिष्ठ कर्मता विशिष्टा चैत्रनिष्ठ कर्तृता निरूपिका अनुकूलत्व संबंधेन गमन विशिष्टा वर्तमान कालीन भावना इति बोधः भवति। चैत्रनिष्ठ कर्तृता निरूपकत्वञ्च भावनायां चैत्रवृत्तित्वमेव, परन्तु कर्तृत्वम् अखण्डोपाधिः प्रथमार्थः इति स्वीक्रियते। वार्तिककार मतानुसारेण वार्तिककारास्तु अभिहितकारकवाचिनी प्रथमा इत्याहुः, अभिहिते प्रथमा इति वार्तिकम्। एवञ्च आख्यातार्थ भावना मुख्य विशेषक बोधः तैः स्वीक्रियते। एतेषां मते कार्यकारण भावे लाघवं भवति। एक एव कार्यकारणभावः एक एव कार्यकारणभावः नैयायिकादिमते न भवति। तस्य तस्य पदार्थस्य तस्मिन् तस्मिन् पदार्थे अन्वयार्थं कार्यकारणभावः स्वीकर्तव्यः भवति। एतादृश शब्दबोधं प्रति एतादृश उपस्थितिः कारणम्, एतादृश सौभिव्याहारज्ञानं कारणम् इत्यादिकं वक्तव्यं भवति। तत्र भाट्टमते सर्वेषां पदार्थानां प्राथमिकः बोधः यद्यपि भावना मुख्य विशेषकः भवति, तथापि व्यवहार औपयिकः कश्चन बोधः भवति। सः बोधः पार्ष्ठिकः स्वीक्रियते, स च मानसः। स एव बोधः प्रतिबद्ध्य प्रतिबंधक भावादौ उपयुज्यते इति ते वदन्ति। विस्तरेण एतत् प्रतिपादितं भाट्टहस्ते, तत्र वयं द्रष्टुं शक्नुमः। वैयाकरणानां मतं पश्यामः। वैयाकरणास्तु
भावप्रधानम् आख्यातम् इत्यत्र भावशब्दः धात्वर्थः केवल शुद्धः भावयत्यभिधीयते इति प्राचीन व्यवहारानुरोधेन धात्वर्थमेव ब्रूते। अतः आख्यातं नाम तिङन्तं, तिङन्तस्थले भावः धात्वर्थः एव मुख्यविशेष्य। भावो नाम क्रिया, न क्रियाया एव तत्र मुख्यविशेष्यत्वम् इति वदन्ति। भाट्टास्तु भावशब्देन भावनां वदन्ति, आख्यातपदेन तिङं वदन्ति केवलम्। अयं भेदः। एतेषां मते शब्दबोधः कथम् इति चेत् चैत्रः ग्रामं गच्छति इत्यत्र ति इति आख्यातस्य कर्ता अर्थः। लः कर्मणि च भावे च कर्मकेभ्यः इति सूत्रेण तत्र कर्तृर्थकत्वं ज्ञायते। कृतिः नार्थः। यद्यपि कृतौ शक्ति स्वीक्रियते चेत् लाघवं भवति, तथापि अनुशासनं परिपालनीयम् इति आख्यातस्य कर्ता अर्थः। तत्र एकवचनमपि वर्तते, तच्च एकवचनम् एकत्वार्थकम्। एकत्वस्य कर्तरि अन्वयः एककर्तृकं गमनम् इति अन्वयः लब्धः। ग्रामम् इत्यत्र कर्मणि द्वितीया, ग्रामकर्मकं गमनं ग्रामाभिन्न कर्मकं गमनम् इति अत्र लभ्यते। अनन्तरं चैत्रः इत्यस्ति। तत्र प्रथमा विभक्तेः कर्ता अर्थः। चैत्रकर्तृकं ग्रामकर्मकं एक आश्रयकं नाम एककर्तृकम्। आश्रये तु तिङस्मृताः इत्युक्तमस्ति। तत्र कर्ता कर्तृत्वेन नोच्यते, आश्रयः इत्युच्यते। एकाश्रयकं गमनं चैत्रकर्तृकं ग्रामकर्मकं एकाश्रयकं वर्तमानकालीनं गमनम् इति बोधः तत्र स्वीक्रियते। चैत्रेण गम्यते ग्रामः इत्यत्र गमनस्य फलं संयोगः, ग्रामसंयोगः। तत्र एवं वक्तव्यम्, चैत्र कर्तृकः यः ग्रामनिष्ठः संयोगः तादृश गमनानुकूल व्यापारः इति बोधः तत्र विवक्षितः। तत्र वैयाकरणानां मते धात्वर्थस्य मुख्यविशेष्यत्वं सर्वत्र स्वीक्रियते। अत एव ते पश्यमृगो धावति इत्यत्र मृगकर्तृक धावनस्य दर्शनं बोध्यते इति वदन्ति। आह च
भगवान् भाष्यकारः क्रियापि क्रियया ईप्सिता भवति कया क्रियया संदर्शनादि क्रियया इति। नैयायिकास्तु पश्य मृगो धावति इत्यत्र मृगो धावति तुम पश्य इति तुम पद अध्याहारेण बोधं वदन्ति। तेषां पक्षे भाष्य सिद्धा एकवाक्यता नास्ति। परन्तु नवीनाः नैयायिकाः तत्रापि एकवाक्यता वाक्यैकवाक्यतां पदैकवाक्यतां च प्रतिपादयन्ति। पश्य मृगो धावति इत्यत्र धावन विशिष्ट मृगः वाक्यार्थः तादृश वाक्यार्थ कर्मक दर्शनं बोध्यते। वाक्यार्थस्य कर्मत्वात् द्वितीयायाः प्रसक्तिर्नास्ति इति वदन्ति ते। एतादृश प्रयोगाः तैः तत्र बहुलं प्रतिपाद्यन्ते। जानामि सीता जनकप्रसूता पश्य लक्ष्मण पंपायां बकः परमधार्मिकः इत्यादि प्रयोगाः तत्र प्रदर्शिताः सन्ति। तद्विषये विचारः तत्र शास्त्रग्रन्थेषु वर्तते। भूषणसारव्याख्यानेषु प्रणपत्रेषु च विचारः वरीवर्ति। इतः परं प्राभाकरमतं पश्यामः। प्राभाकरमते अपूर्वं वाक्यार्थः आख्यातस्य तावत् यद्यपि कृतिः अर्थः परन्तु लौकिकवाक्ये क्रिया कार्यं मुख्य विशेष्यतया बोध्यते। विधिवाक्यस्यैव हि प्रामाण्यं तैः स्वीक्रियते। विधिवाक्यस्थले च अवश्यं लिङ्गादिः भवति इति कृत्वा लिङ्गाद्यर्थः अपूर्वं मुख्यविशेष्यं सर्वत्र वाक्यार्थे भवति इति तेषाम् आशयः। अस्य विवरणं प्रकरणपञ्चिकायां तत्त्वचिन्तामणौ अपूर्ववादे च अस्माभिः विस्तरेण द्रष्टव्यं भवति। एवं मुख्यविशेष्य विचारे विशिष्टाद्वैतिनः श्रीभाष्ये एवं वदन्ति। आख्यातस्य कृतिः नार्थः कर्ता अर्थः कर्म वा अर्थः भावो वा अर्थः एवञ्च आख्यातार्थः कर्त्रादिः मुख्यविशेष्यः वक्तव्यः इति तेषां निरूपणप्रक्रिया। तत्र अर्वाचीन विशिष्टाद्वैत वेदांत ग्रंथेषु अस्य विस्तरः अस्माभिः द्रष्टव्यः। एतावत्पर्यन्तं मुख्यविशेष्य विषये अस्माभिः सामान्यतः किञ्चित् अवलोकनं कृतम्। अयं शाब्दबोधः औपादानिकः इति श्रीकराचार्यस्य एकं मतं वर्तते। किं नाम औपादानिकत्वम् इति चेत् शाब्दबोध सामग्री अर्थापत्ति सहिता यदा भवति तदानीं जायमानः बोधः सः औपादानिकबोधः। उपादानम् अनुपपत्ति सहिता शाब्दबोध सामग्री इति तैः लिखितं वर्तते। एवमपि शाब्दबोधः उच्यते तैः।
शाब्दबोधः तावत् नापेक्षितः पृथक् प्रमितित्वेन इति वैशेषिकाः स्वीकुर्वन्ति। इदं तु अन्यैः न स्वीक्रियते। कुतः इति चेत् शाब्दबोधस्य पृथक् प्रमितित्वाभावे वेदानां शाब्दबोधजनकानां अनुमानविधया प्रामाण्यं यदि उच्यते तर्हि वेदानाम् अनुवादत्वापत्तिः प्राप्तार्थबोधकत्वापत्तिः वेदानां प्रामाण्यस्य हानिर्भवेत्। अतः शब्दस्य पृथक् प्रामाण्यं वक्तव्यमिति प्रायः सर्वे दार्शनिकाः। एवञ्च एतावत्पर्यन्तम् अस्माभिः शाब्दबोधप्रक्रिया सामान्यतः तत्तन्मतानुसारेण प्रतिपादिता वर्तते। श्वः तात्पर्यज्ञानम् अधिकृत्य विचारयामः। नमस्कारः।